श्रीपरमात्मने नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। सकलसौभाग्यदायकं श्रीविष्णुसहस्रनामस्तोत्रम् हरिः शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परःशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुक्तातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्यभुं देवदेवमनन्तं पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषम् अव्ययम्। ध्यायन् स्तुवन् नमस्संश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं
यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवे प्रम्णन् सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां परमोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नर सदा परमं यो महत्तेज परमं यो महत्ब्रह्म परमं यो महत्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानं च मङ्गलं दैवतं दैवतानां च भूतानायप्रयः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यावभूतनि रथाङ्गपालिरुक्षाब्द विधिन्यपम् गिशामासमयः सारपितवचम् केतुः सुदर्शनपाणः इतिवित्तन्नः श्रीविश्वरूपरि बिभ्राणम् श्रीमहाविष्णुपीठपरके सहस्रनाम स्तोत्रपाद विनियोगम् सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलकौस्तुभश्रियं स्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्रामनं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषसाक्षी क्षेत्रचौक्षर एव च योगो योगविदां वेत्ता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भाव
शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षः प्रतरदनः प्रभूतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धसिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिः श्रुतः वसुर्वसुमना सत्यः समात्मः संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवा अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदो व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुर्मोघ शुचिरूर्जितः अतीन्द्रसङ्ग्रह सर्गोधितात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महद्युतिः अनिर्देश्यवपुः श्रीमानमेयात्मा महाप्रीतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनापनागतिः अमच्युः सर्वदिक्सिंहः सन्धवता सञ्चिरास्तिरः अरोदुर्मर्षिर्जास्ता विश्रुतपासरिः कुर्गुर्गमो धाम सत्तिः सिकिङ्कपराधम्यः निनिशो निनिशः सुत्तिवाचस्तन्तीर्दोदति
उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिष्योऽन्तकः अजो महार्हः स्वाभाव्योजितामिति प्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य त्रितज्ञो मेदिनीपतिः त्रिपदस्त्रिशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चिप्रदुदाधरः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महानाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमा सुधन्वाखण्डपरशुरदारुणो प्रवीणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः दृशामासामगसामनिर्वाणं भेषजं भिषक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्तिदः स्रष्ककुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिव श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांवर श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमानल्लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षुर्नीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशन् अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा
वसुप्रदो वासुदेवो वसुरवसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूर्षेणो यदुश्रेष्ठः सन्निवासः सुयामनः। भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किञ्यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरचलश्चल अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः नग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रज चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दोरत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविज्जनः सुवर्णबिम्बुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चानुरान्ध्रनिषूदनः सहस्रार्चि सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महा अधृतः स्वधृतः स्वास्यः वंशो वंशवर्धनः भारवृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धन्नो दमयिता दमः
अपराजितः सर्वसहो नियन्ता नियमो यमः सुत्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत विभो रविर्विरोचनः सूर्य सवितारविलोचनः अनन्तो हुत भक्ता सुखदो नैकजोऽग्रजः अनिरविन्नः सदामर्षिलोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकर अक्रूरः पेशनो तक्षो दक्षिरः शमिराम्बरः दिक्वक्तनोरोक्तपयः पुनः शबरकेतकः उत्पारा पुष्कृतिः ब्रह्म्यो उस्वत्मनाशनः हेरः ऋक्षरः समतोजिरः परवस्कृतः अधोत्तरो करो लक्ष्मी सुबेरो रुचिरामदः जगतो जन्माविर्देवो वीरपराकरः आधारनिर्योधाका पुष्पहासः प्रजाधरः ऊर्ध्वः सत्तभाचारः प्राणदः कर्णः मनः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वाय यज्ञङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दनः स्रष्टा क्षितीश पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधर रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नम इति वनमाली गदीशार्ङ्गि चङ्खि चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इदं कीर्तनीयस्य केशवस्य महात्मनः
नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् य इदं शृणुयान्नित्यं यश्चापि परिकीर्तये नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणस्याक्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्याच्छूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजा भक्तिमान्यः सदोत्थाय शुचिस्तगतमानसः सहस्रं वासुदेवस्य नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलाश्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् न भयं वचिदाप्नोति वीर्यं तेजश्च विन्दतिः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धना भयान्मुच्येत भीतस्तु मुच्येतापन्न आपन् दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयम् इमं स्तवं भगवतो विष्णोर्वासेरकीर्तितम् पथे परिच्छे पुरुषः श्रेयमापं सुखं च विश्वेश्वरमदं देहं जगतः प्रभुं ययम् न ते यान्ति पराभवम् उन्नमाइति एजुरे उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमम् भक्तानामनुरक्तानां त्राता भवजनार्दनः श्रीभगवानुवाच यो मां नाम सहस्रेण
स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वररुवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम नाम वरानन नम इति नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ॐ नम इति तत्सदिति श्रीमहाभारते शतसाहस्र्याम संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्तत् सकलं परस्मै नारायणायति समर्पयामि इति श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं सम्पूर्णम् सर्वसम्पदं लोकाभिरामं श्रीरामं भूयो भूयो
शराय च खण्डिताखिलदैत्याय रामायापन्निवारिणी रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानो रक्षेतान् रामलक्ष्मणौ सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्ममाग्रतो नित्यं राम पातु स लक्ष्मणम् अच्युतानन्त गोविन्द नामोच्चारणभेषजा नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यमुद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परं नास्ति न दैवं केशवात् परं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरि आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तु ते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम् सर्वदेव नमस्कार केशवं प्रति गच्छति। देशनिष्कण्टकः पन्था यत्र सम्पूज्यते हरि कुपथं तं विजानीयात् गोविन्दरहितागमम्। सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत् फलम् तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वं व्यपोहति। दह्यन्ते रिपवस्तस्य सौम्याः सर्वे सदाग्रहा विलीयन्ते च पापानि स्तवेह्यस्मिन् प्रकीर्तिते। येन ध्यातः श्रुतो येन येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुरा सर्वे समर्चिताः।
इह लोके परे वापि न भयं विद्यते क्वचित् नाम्ना सहस्रं योधिते द्वादश्यां मम सन्निधौ शनैर्दहन्ति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवम् पठेन्नाम सहस्रं तु गवां कोटिफलं लभे शिवालये पठेन्नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणेर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यन्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति ॐ नमो भगवते वासुदेवाय वरे परमात्मने नमः हरि ओम तत्सत्।